सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। राजा वसुधेन्द्रः प्रतापवान् धार्मिकः प्रजावत्सलः च, अतः तस्य राज्यं शत्रुपीडाविहीनम् आसीत्। राज्ञः महान् खेदः नाम अपत्यं किमपि नास्ति इति। मम दिवङ्गतेः अनन्तरम् अस्य राज्यस्य का गतिः भवेत् इति महती चिन्ता तस्य। कदाचित् मन्त्री तम् अवदत्, महाराज, पुत्रकामेष्टियागः अनुष्ठीयताम्, ततः सन्तानप्राप्तिः भवितुम् अर्हति इति। राजा पुत्रकामेष्टियागं कृतवान्। यागाङ्गतया भूरिदानम् अपि कृतम्। यागस्य अन्ते अशरीरवाणी श्रुता, औरससुपुत्रप्राप्तिभाग्यं तव नास्ति, अतः योग्यः बालकः दत्तकरूपेण स्वीक्रियताम् इति। एतस्य श्रवणात् राज्ञा महती निराशता प्राप्ता। देवनिर्णयः परिवर्तयितुं न शक्यः, अतः दत्तकपुत्रस्य अन्वेषणाय प्रयासः एव वरम् इति सः अचिन्तयत्। देशस्य उत्तराधिकारी सुयोग्यः भवेत् इत्यतः दत्तकत्वयोग्यस्य अन्वेषणाय सः स्वयं निर्गतः। सञ्चारसमये कश्चन तरुणः तेन दृष्टः, यश्च स्वपुरतः पर्णं प्रसार्य रोटिकाः खादितुम् उद्यतः आसीत्। तावता कश्चन याचकः आगत्य, आर्य, महती बुभुक्षा मम, खादितुं किञ्चित् दीयताम् इति अवदत्। सः तरुणः पर्णम् उन्नीय सर्वाः रोटिकाः तस्मै याचकाय अयच्छत्। सः याचकः आशीर्वादं कृत्वा सन्तोषेण ततः निर्गतवान्। राजा तं तरुणम् उपसर्प्य स्वस्य परिचयं श्रावयित्वा अवदत्, अहं भवन्तं दत्तकरूपेण स्वीकृत्य राज्यस्य उत्तराधिकारितां भवते दातुमिच्छामि इति। तदा सः तरुणः अवदत्, यदि भवान् मां दत्तकरूपेण स्वीकुर्यात् तर्हि न आक्षेपः मम, किन्तु राज्यं स्वीकृत्य किं क्रियेत मया? त्यागात् एव मोक्षः इति मम चिन्तनम्। तदा राजा अवदत्, राज्यस्य उत्तराधिकारित्वम् अङ्गीकृत्य कर्तव्यबुद्ध्या राज्यं पाल्यताम्, किन्तु फलप्राप्तौ इच्छा मा क्रियताम्। कर्तव्यत्यागः त्यागपदवाच्यः न, फले अनासक्तिः एव वास्तविकः त्यागः। भवादृशं जनमेव अहम् अन्विष्यन् आसम् अद्यावधि। दैवयोगात् अद्य भवान् प्राप्तः इति। ततः तं तरुणं दत्तकरूपेण स्वीकृत्य राज्यपालनादिकं तस्मै समर्प्य राजा पत्न्या सह वनं गतवान्।